अवलोक्य शैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वामभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन् गर्गोदितो निर्गदितो निजाय वर्गाय तातेन तव प्रभावः पूर्वादिगस्त्वय्यनुराग एषा ऐधिष्ठदावत् बहुमान् अभारः ततो वमानोदित तत्त्वबोधः सुराधिराजः सह दिव्यगव्या उपेत्य तुष्टावसनष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिना ते स्नेहस्नुतैस्त्वां सुरभिपयोभिः गोविन्दनामाङ्गितमप्यषिञ्चत् ऐरावतोपाहृतदिव्यगङ्गा पातोभिरिन्द्रोऽपि च जातहर्षः गोविन्द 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 स्नेहस्नुतैस्त्वां सुरभिपयोभिः गोविन्दनामाङ्गितमभ्यषिञ्चत् ऐरावतोपाहृतदिव्यगङ्गा पातोभिरिन्द्रोऽपि च जातहर्षः जगत्त्रयेशे त्वयि गोकुलेशे तदाभिषिक्ते सति गोपवाटः नाकेऽपि वैकुण्ठपदेभ्य लभ्यां श्रियं प्रपेदे भवदः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतुमगापुरीं त्वं तां वारुणीं कारणमत्यरूपः ससम्भ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्य तातम् उपागतस्तत्क्षणमात्मगेहं पिता वदत्तच्चरितं निजेभ्यः हरिं विनिश्चित्य भवन्तमेदान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तत् दुरापमन्यै त्वमधिदृशस्तान् पुरत्परानन्दरसप्रवाहप्रपूर्णकैवल्य महापयोधो चिरं निमग्नाः खलु गोपसङ्गाः त्वयैव भूमन् पुनरुद्धृतास्ते करपदरवदेवं देवकुत्रावतारे परपदमनवाप्यं दर्शितं भक्तिभाजा ददिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मामामयेभ्यः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।